श्री दत्त प्रार्थना चतुष्कम श्री गणेशाय नमः समस्तदोषशोषणं स्वभक्तचित्ततोषणं निजाश्रितप्रपोषणं यतीश्वराग्रभूषणं त्रयीशिरो विभूषणं प्रदर्शितार्थदूषणं भजे त्रिजं गतैषणं विभुं विभूतिभूषणं समस्तलोककारणं समस्तजीवधारणं समस्तदुष्टमारणं कुबुद्धिशक्तिजारणं भजद्भयाद्रिधारणं भजत् रणं हरिं स्वभक्ततारणं नमामि साधुचारणं नमाम्यहं मुदास्पदं निवारिताखिलापदं समस्तदुःखतापदं मुनीन्द्र वन्द्यते पदं, पदं।, पदं। यदञ्चितान्तरामदं विहाय नित्यसम्मदं प्रयान्ति नैव तेऽभिदं मुहुर्भजन्ति चाविदं प्रसीदसर्वचेतने प्रसीदबुद्धिचेतने स्वभक्तरिन्निकेतने सदा म्भदुःखशातने त्वमेव मे प्रसूर्मता त्वमेव मे प्रभोपिता त्वमेव मेऽखिले हि तार्थदोऽखिलार्तितोविता इति श्रीमद्वासुदेवानन्दसरस्वतीविरचितम् श्रीदत्तात्रेयप्रार्थनाचतुष्कं सम्पूर्णम्